तेनाक्षरसमाम्नान्यधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै ब्रह्मवेदं वाक्यकारं वरेण्यं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं शक्तिस्मै ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो गुरुभ्यः। एतावता अस्माभिः कः विषयः अधीतः? पूर्वं दुहादिविषये प्रधान अप्रधानकर्म विचारः आगतः। तदनन्तरं प्रधानत्वम् अप्रधानत्वं किमपि नास्ति, सर्वं प्रधानकर्म भवति, सर्वत्रापि कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्ध्यति इत्यपि अधीतम्। अनन्तरं व्यापारद्वयम् अङ्गीकृत्य तत्र ईप्सिततमत्वात् कर्मसंज्ञा इति निरूपितम्। तथापि ईप्सिततमम् इति गवादीनां ईप्सिततमत्वं वक्तुं न शक्यते इति प्रतिपादितम् एतावता। अतः प्रधानकर्म अप्रधानकर्म इति भागद्वयमेव योग्यं भवति, सर्वमपि प्रधानं कर्म इति वक्तुं न शक्यते इति एतावता साधितम्। अनन्तरं कः विषयः? पूर्वं कारिकायां का कारिका नाम 370 अन्तर्भूतनिजर्धानां दुह्यादीनां निजन्तवत् इति कारिका अधीता। तस्यां कारिकायां कः विषयः पठितः? निजर्धः दुह्यादिषु धातुषु अन्तर्भूतः वर्तते, अर्थात् निचं विहाय अपि सः प्रेरणार्थः दुहादिषु लक्ष्यते। अतः कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा भवति इति तत्र अधीतम्। सः विषयः अधुना अत्र अपाक्रियते। नाम सः वस्तुतः सिद्धान्तः नास्ति इति अत्र अस्यां कारिकायां बोधयति। किमुक्तम्? यत् पुनरेतदुक्तं दुह्यादीनां निजन्तवत् सिद्धं पूर्वेण कर्मत्वमिति तत्राप्याह। पुनरेतदुक्तं किमुक्तं? दुह्यादीनां निजन्तवत् सिद्धं पूर्वेण कर्मत्वं। पूर्वेण नाम कर्तुरीप्सिततमं कर्म इति पूर्वेण सूत्रेण निजन्तवत् दुह्यादीनामपि कर्मत्वं सिद्धम् इति यदाह तद्विषये अत्र कारिकां वदति। निजन्ते च यथा कर्ता सक्रियः सन् प्रयुज्यते, नयत्यादौ तथा कर्ता निष्क्रियोऽपि प्रयुज्यते इति। नयति इति विषयः अपि तस्मिन्नेव प्रसङ्गे पूर्वम् अधीतः, ततः प्रागधीतः। नयत्यादिषु अपि व्यापारद्वयं भवति इति सः अत्र स्वीकार्यः। नयति इत्यनेन दुहादीनामपि सर्वेषां ग्रहणम्। अजां ग्रामं नयति नाम ग्रामम् अजा गच्छति, कश्चन अन्यः नयति, अतः तत्र क्रियाद्वयं वर्तते। एवं दुहादिषु अपि धातुषु क्रियाद्वयं सम्भवति इति यत् पूर्वं प्रतिपादितं। तस्मिन् प्रसङ्गे निजन्ते च यथा कर्ता सक्रियः सन् प्रयुज्यते। निजन्तधातुषु एकः प्रयोजकः भवति, अन्यः प्रयोज्यः भवति। प्रयोजककर्ता किं करोति? व्यापारवान् भवति। प्रयोजककर्तरि प्रेरणव्यापारः कश्चन भवति। चैत्रः मैत्रं ग्रामं गमयति, अथवा दशरथः रामं वनं गमयति इति वाक्यं पश्यामश्चेत् किमपि केनापि आहूता वा? अहम् भवतु। दशरथः रामं वनं गमयति। अत्र गमयति इति गमि इति निजन्तः। तस्मिन् निजन्ते यः व्यापारः सः कुत्र अस्ति? दशरथे अस्ति। दशरथे विद्यमानः व्यापारः कः? रामवनगमनानुकूलव्यापारः।
गमनानुकूलव्यापारः रामे अस्ति, तदनुकूलव्यापारः पुनः दशरथे अस्ति इति प्रयोजककर्तरि कश्चन व्यापारः निजन्ते स्थले दृश्यते। कथं सक्रियः सन् नाम तत्र व्यापारः स्पष्टं स्फुटं दृश्यते। नयत्यादौ तथा कर्ता निष्क्रियोऽपि प्रयुज्यते। नयति दुह्यति एतेषु तु कर्ता निष्क्रियः अपि क्रियारहितः सन्नपि प्रयुज्यते इति अर्थः। अर्थात् निजन्ते यथा कर्ता प्रयोजककर्ता सक्रियः दृश्यते तथा नयत्यादौ सक्रियः न दृश्यते तथापि निष्क्रियः प्रयुज्यते इति एतस्याः कारिकायाः अर्थः वर्तते। गमयति ग्रामं देवदत्तमित्यादौ निजन्ते प्रकृतिप्रत्ययवाच्ये द्वे क्रिये भिन्ने प्रतीयेते इति तदपेक्षं द्वयोः कर्मत्वं युज्यते। द्वे क्रिये भिन्ने प्रतीयेते नाम एका क्रिया गमन केवलं गमधातुना उच्यमाना क्रिया गमनानुकूल व्यापारः। अपरा क्रिया का गमी इति निजन्तेन उच्यमाना क्रिया इति क्रियाद्वयं प्रतीयेते। क्रिये द्वे प्रतीयेते। गान्धोग्धिपयः इत्यादौ तु प्रकृतिवाच्या एका एव क्रिया इति कथं कर्मद्वययोगः? दोग्धि दुह्यते इति पूर्वं कर्मणि प्रयोगः। दोग्धि इति कर्तरि लटि प्रयोगः। गां दोग्धि दुह धातोः एषः अदादिधातुः अतः दोग्धि इति लट्लकारे प्रथमपुरुष एकवचने रूपं भवति। गां दोग्धिपयः इत्यत्र दोग्धि इति यः केवलः धातुः अस्ति तत्र तु प्रकृत्या एकः एव खलु व्यापारः उच्यते। कथं कर्मद्वययोगः इति प्रश्नः। यथा गमयति इत्यत्र गमधातुना एकः गमि इति निजन्तेन अपरः बोध्यते तथा दुह इति धातुना क्रियाद्वयं न बोध्यते। कथं तत्र कर्मद्वययोगः इति प्रश्नः। न चापि अन्तर्भूतनिजर्थत्वेन तदुत्पत्तिः निजर्थस्य अत्र अयोगात्। प्रैषो हि निजर्थः स च प्रवृत्तिक्रियस्य सव्यापारस्य कर्तुरुत्पपद्यते तथा हि तस्य स्वतन्त्रस्थप्रयोजको यो हेतुः तद्व्यापारः निजुक्तः। अतः एव अप्रवृत्तक्रियाणां करणादीनां प्रयोजकस्य स्वतन्त्रस्य कर्तुर्हेतुसंज्ञा न भवति। पश्यन्तु अत्र किं वदति। अन्तर्भूतनिजर्थमाश्रित्य अत्र क्रियाद्वयम् अथवा कर्मद्वयम् इति वक्तुं शक्यते इति न च वाच्यं। कुतः? निच् कदा प्रयुज्यते इति विषयः अत्र उपस्थाप्यते। स च प्रवृत्तिक्रियस्य सव्यापारस्य कर्तुः उपपद्यते। यत्र कर्ता वर्तते कर्तरि कश्चन व्यापारः प्रयोजकव्यापारः यथा देवदत्ते विद्यमानः देवदत्तं त्यजामः दशरथे विद्यमानः गमनानुकूलव्यापारानुकूलव्यापारः तथा अस्ति चेत् तथा हि तस्य स्वतन्त्रस्य प्रयोजकः यः हेतुः तद्व्यापारः निजुक्तः। कश्चन व्यापारः रामे विद्यमानः व्यापारः सः स्वतन्त्रः गमनानुकूलव्यापारे स्वतन्त्रः। तस्य स्वतन्त्रस्य प्रयोजकः दशरथः सः हेतुः नाम कारणम् इति नास्ति अत्र अर्थः। हेतुः इत्यपि एका संज्ञा पाणिनिना कल्पिता। कस्य हेतु इति संज्ञा भवति? स्वतन्त्रस्य प्रयोजकः यः भवति स्वतन्त्रं कर्तारं यः प्रेरयति तस्य हेतु इति संज्ञा कर्ता इत्यपि संज्ञा भवति। एवं तस्य स्वतन्त्रस्य प्रयोजकः यः हेतुः तद्व्यापारः निजुक्तः। प्रयोजके विद्यमानः व्यापारः निच् इति प्रत्ययेन उक्तः। अत एव नाम एवं स्वीकारादेव। कथं स्वीकारात्? स्वतन्त्रस्य प्रयोजकः एव हेतुः भवति तत्रैव निज् भवति इति स्वीकारादेव किं निष्पन्नं? करणादीनां प्रयोजकस्य स्वतन्त्रस्य कर्तुः हेतुसंज्ञा न भवति। करणादीनां प्रयोजकस्य स्वतन्त्रस्य कर्तुः करणादयः ये वर्तन्ते
तेषां प्रयोजकाः अर्थात् एतत्तु सर्वैः अवगन्तुं शक्यते एतावता यदुक्तं तत् सर्वैः न शक्यते अवगन्तुम् इति नास्ति अर्थः विवरणं विना सर्वे अवगन्तुं शक्नुवन्ति कथं पूर्वम् अस्माभिः पठितं कारकविषये निष्पत्तिमात्रे कर्तृत्वं सर्वत्रैव अस्ति कारके इति कारिका काचित् पठिता तस्मिन् प्रसङ्गे एव कर्तुः अधीनं वर्तते येषां तेषां तु स्वातन्त्र्याभावात् कारकत्वं तु भवति न तु कर्तृत्वं कर्ता कः यस्य अधीने अन्यानि कारकाणि भवन्ति यान् सर्वान् अपि कश्चन स्वयम् आगत्य क्रियायां योजयति सः कर्ता इति अस्माभिः लक्षणं किञ्चित् अधीतम् अतः देवदत्तः स्थाल्यां काष्ठैः ओदनं पचति इति वाक्यमस्ति चेत् देवदत्तः एव अधुना स्थालीं तत्र उपस्थापयति चुल्लीं ज्वालयति तण्डुलान् निक्षिपति एवम् अनन्तरं काष्ठान् प्रेरयति इति काष्ठानि प्रेरयति एतानि सर्वाण्यपि कार्याणि कर्तृ अधीनानि सन्ति यद्यपि एतेषु सर्वेष्वपि क्रियाकरणसामर्थ्यम् अस्ति तथापि यदा कर्ता एतान् प्रेरयति तदा एते तस्मिन् कर्मणि समर्थाः भवन्ति प्रवर्तितुम् अथवा एते एव स्वयं प्रवृत्ताश्चेत् तेषां कर्तृत्वम् इति पूर्वम् अधीतं तेन किम् एतेषां प्रेरकः कश्चन अस्ति सः कर्ता केषां करणादीनां कारकाणां कश्चन प्रेरकः भवति इति कृत्वा सः कर्ता तस्य अधीने विद्यमानत्वात् एतेषाम् अन्याः संज्ञाः भवन्ति इति अस्ति खलु तेन किम् अत्र सम्बन्धः यदि स्वतन्त्रस्य कर्तुः प्रयोजकः हेतुः इति न स्वीकुर्वन्ति यः कोऽपि प्रयोजकः हेतुः इति अङ्गीकुर्वन्ति तर्हि करणादीनां कारकाणां प्रयोजकः यः अस्ति कर्ता स्वतन्त्रः तस्यैव प्रयोजकव्यवहारः तस्यैव हेतुसंज्ञा भवेत् विषयः अवगतो वा प्रयोजकः नाम स्वतन्त्रस्य कर्तुः प्रयोजकः न तु अन्येषां कारकाणां प्रयोजकः अतः करणस्य प्रेरकः प्रयोजकः यद्यपि कर्ता अस्ति देवदत्तः परन्तु तस्य हेतुत्वं न भवति अतः तत्र निच् प्रत्ययस्य विवक्षा अपि न भवति कुतः सः कर्तुः प्रयोजकः नास्ति कस्य प्रयोजकः अन्यस्य कस्यचित् कारकस्य प्रयोजकः अतः तस्य स्वतन्त्रस्य केवलं कर्तृसंज्ञा भवति न तु हेतुसंज्ञा अतः तद्योगे निजपि न भवति इति अत्र स्पष्टीकरोति एतेन किं सिद्धम् इति चेत् अन्तर्भूतनिजर्थमादाय कर्मद्वयं सिद्धम् इत्यपि वक्तुं न शक्यते यतोहि यस्य कस्यापि प्रयोजकस्य हेतुत्वं न भवति स्वतन्त्रस्य प्रयोजकश्चेदेव हेतुः भवति तादृशः अर्थः अत्र नास्ति इति कृत्वा वयम् अन्तर्भूतनिजर्थमाधारीकृत्य अथवा आश्रित्य कर्म वक्तुं न शक्नुमः इति तदेवं गवादेः निष्क्रियत्वान्न तद्व्यापारेणाप्यमानत्वात् पया आदेः कर्मता अपि तु दोहेन देवदत्तव्यापारेणैव गोपयसोः द्वयोः अपि आप्यमानत्वम् इति अतिशययोगात् पय आदेरेव पूर्वेण कर्मत्वं गवादेस्तु अकथितमित्यनेन आरभ्यते तदेवं गवादेः निष्क्रियत्वात् अत्र कः विषयः नाम पूर्वं यथा देवदत्तः अथवा दशरथः रामं वनं गमयति इत्यत्र दशरथः इति कर्ता अस्ति सः प्रेरयति रामम् इति स्पष्टम्
तथा गां दोग्धिपयः इत्यत्र अर्थात् देवदत्तः गां पयः दोग्धि इति वाक्यमस्ति। एतस्मिन् वाक्ये तु गवादयः ये सन्ति तेषां प्रयोजकत्वं नास्ति, प्रेरणा नास्ति तेषु। निष्क्रियत्वात् कुतः तत्र व्यापारः नास्ति। यथा दशरथादिषु रामगमनाय प्रेरणव्यापारः दृश्यते तथा गवादिषु क्षीरक्षरणव्यापारः पृथक् स्फुटं न दृश्यते। अवगतं वा इदम्? सन्ध्या भवत्याः किमर्थं प्रतिदिनं प्रायः क्लेशः भवति? तत्र वातावरणे समस्या वा श्रवणे सर्वदा काचित् समस्या भवति। अधुना श्रूयते वा? इदानीं श्रूयते खलु? भवतु। अत्र विषयः कः? यथा दशरथे रामवनगमनाय यः यत् प्रेरणम् अपेक्षते सः व्यापारः दशरथे अस्ति। भवतु, एतस्मिन् प्रसङ्गे पुनः कथायाः भिन्नः विषयः आयाति इति कृत्वा भवतु, वास्तविकता अन्या इति। देवदत्त यज्ञदत्त इति वदामि चेत् तत्र स्फुटं नास्ति। अथवा गुरुः शिष्यं ग्रामं गमयति, अत्र स्फुटमस्ति खलु। गुरुः शिष्यं ग्रामं गमयति। गुरौ कः व्यापारः? शिष्यस्य ग्रामगमनाय यः व्यापारः अपेक्षते तस्य प्रयोजकव्यापारः गुरौ अस्ति, प्रेरयति गुरुः। एवं च अत्र गुरौ विद्यमानः व्यापारः यथा स्फुटं भासते, क्रिया यथा गुरौ भासते, तथा गवी गोदोहनक्रियायां व्यापारः यः प्रयोजकव्यापारः अपेक्षते सः स्फुटं न भासते इति कृत्वा तत्र गवादीनां कर्मत्वमेव न सिद्ध्यति इति वदति। गवादेः निष्क्रियत्वात् न तद्व्यापारेण आप्यमानत्वात् पयादेः कर्मता। गवादेः निष्क्रियत्वात्, गवादिषु क्रिया एव नास्ति। अर्थात् अत्र गवादिषु क्रिया नास्ति इत्यस्य कथम् अन्वयः कर्तव्यः नाम, यथा शिष्ये विद्यमानः गमनानुकूलव्यापारः तथा गवि कश्चन व्यापारः न दृश्यते, स्फुटं न भासते। नाम तत्र अन्वयः तथा वदामश्चेत् ईषत् सारल्यं भवति। शिष्यः ग्रामं गच्छति, गुरुः शिष्यं ग्रामं गमयति। तर्हि शिष्यः ग्रामं गच्छति इति सन्दर्भे शिष्यस्य ग्रामगमने कश्चन व्यापारः अस्ति। तस्य व्यापारस्य प्रेरणत्वेन तस्मिन् गुरौ पुनः अन्यः कश्चन व्यापारः अस्ति। अत्र गोपालकः वा देवदत्तो वा कश्चन गां पयः दोग्धि इति वर्तते। तत्र आदौ गवि कश्चन व्यापारः भवेत्, अनन्तरं गवि विद्यमानं व्यापारम् अन्यः कश्चन प्रेरयेत् इति वा अवगन्तव्यम्। परन्तु तथा स्फुटं व्यापारः गवि न दृश्यते। अतः गोनिरूपितकर्मत्वं पयसि नास्ति। यथा शिष्ये विद्यमानगमनानुकूलव्यापारः स्फुटं वर्तते, अतः किं भवति? तत्र विद्यमानः व्यापारः तस्मात् निष्पन्नं फलं तस्य आश्रयः ग्रामे अस्ति इति कृत्वा ग्रामस्य कर्मसंज्ञा। शिष्ये विद्यमानः व्यापारः गमनानुकूलव्यापारः, तेन निष्पन्नं फलम् उत्तरदेशप्राप्तिः, तस्य आश्रयः ग्रामः, अतः तस्य कर्मसंज्ञा। तथा गवी कश्चन व्यापारः एव नास्ति, अतः व्यापारात् जन्यं फलं किञ्चित् वर्तते इति वक्तुमपि न शक्यते।
तस्मात् तत्र कर्मसंज्ञा पयसः गविविद्यमानव्यापारेण निष्पन्नम् इति वक्तुमपि न शक्यते इति बोधयति। अपि तु दोहेन देवदत्तव्यापारेणैव गोपयसोः द्वयोः अपि आप्यमानत्वम् इति अतिशययोगात् पय आदेः एव पूर्वेण कर्मत्वं गवादेस्तु अकथितमित्यनेनैव आरभ्यते इति। किं वदति? दोहः यः वर्तते, दोहनक्रिया या अस्ति, दोहनक्रिया वर्तते देवदत्ते, देवदत्ते विद्यमानेन व्यापारेणैव गोपयसोः अधुना कर्मत्वं सिद्ध्यति। तयोरुभयोर्मध्ये अपि पयसः ईप्सिततमत्वात् कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा सिद्ध्यति। गोः तु कर्मसंज्ञा ईप्सिततमत्वाभावात् कर्तुरीप्सिततमम् इति सूत्रेण न सिद्ध्यति। केन तर्हि सिद्ध्यति? अकथितं च इति सूत्रेणैव सिद्ध्यति इति बोधयति। एवं च अस्यां कारिकायां विषयः कः पठितः अस्माभिः इति चेत् निजन्तस्थले यथा सक्रियः व्यापारः कर्ता सक्रियः सन् प्रयुज्यते तथा नयति दोग्धी इत्यादौ कर्ता सक्रियः सन् प्रयुज्यते, निष्क्रियः क्रियारहितः सन् प्रयुज्यते इति वदति। स्पष्टं खलु? शिष्ये विद्यमानः कश्चन गमनानुकूलव्यापारः, तस्य प्रेरणा गुरुणा क्रियते इति कृत्वा पुनः तस्मिन् कश्चन व्यापारः, अतः स्वतन्त्रस्य व्यापार क्रियाविशिष्टस्य कर्तुः स्वतन्त्रस्य प्रयोजकः अस्ति गुरुः इति कृत्वा तस्य हेतुत्वं नाम हेतुसंज्ञा कर्तृसंज्ञा अपि गुरोः भवति, अतः तत्र नीच् भवति। परन्तु दुह नि इत्यादिषु धातुषु प्रयुक्तेषु तादृशः व्यापारः अजायां वा गवि वा कश्चन न दृश्यते। अतः तत्र पयस् इत्यादीनां गवि अजायां क्रियायाः अभावात् तन्निरूपितकर्मत्वं तेषु न दृश्यते। अतः मुख्या क्रिया या अस्ति नयनक्रिया, दोहनक्रिया, तस्यां क्रियायां कर्ता यः अस्ति देवदत्तः, यज्ञदत्तः, तत्र विद्यमानव्यापारेण निष्पन्नं यत् फलं तदाश्रयत्वात् ईप्सिततमत्वात् च पयस् ग्राम अजा इत्येतेषामेव कर्मसंज्ञा भवति, न तु कर्तुरीप्सिततमं कर्म इति सूत्रेण गोः अथवा ग्रामस्य वा कर्मसंज्ञा इति एतस्याः कारिकायाः अभिप्रायः। एषः सर्वोऽपि विषयः कुत्र विचारितः इति चेत् गां दोग्धि, देवदत्तः गां पयः दोग्धि इति प्रसङ्गे, एवं देवदत्तः अजां ग्रामं नयति इति प्रसङ्गे च। विषयः अवगतो वा सर्वैः? सर्वैः अवगतो वा? तर्हि अग्रे गच्छामः। ननु यथा गच्छन्तं संप्रयुङ्क्ते गमयति इति प्रयोगः, तथा क्षरन्तीं क्षारयति दोग्धा इत्यर्थः इत्याशङ्क्या। यथा गच्छन्तं संप्रयुङ्क्ते गमयति इति प्रयोगः, एतस्य विवरणवाक्यं वर्तते। इदं विवरणवाक्यं नाम यथा गुरुः शिष्यं ग्रामं गमयति इति वाक्यमस्ति। एतस्य कः अर्थः इति चेत् गच्छन्तं कमपि प्रेरयति इति अर्थः। शिष्यः गच्छति, गच्छन्तं शिष्यं गुरुः प्रेरयति इति विवरणवाक्यं। गमयति गच्छन्तं प्रेरयति इति। तथा दोग्धी, दोग्धी नाम
क्षरन्तीं क्षारयति इति विवरणवाक्यं दृश्यते। गौः क्षीरं क्षरन्ती अस्ति, क्षरन्तीं गां दोग्धा क्षारयति इति विवरणवाक्यं लोके दृश्यते। अतः उभयोः समानार्थकत्वं विवरणवाक्ये समानत्वम् अस्ति खलु एवम्। अतः कथं निचः भिन्नं वर्तते इति वक्तुं शक्नोति इति आशङ्क्य अधुना आह किम् भेदवाक्यं तु यन्न्यन्ते नीदुहि प्रकृतौ च यत् शब्दान्तरत्वान्नैवास्ति संस्पर्शस्तस्य धातुना। भेदवाक्यं तु यत् न्यन्ते नीदुहि प्रकृतौ च यत् न्यन्ते वा न्यन्तधातु प्रयोगेऽपि भेदवाक्यं यदुच्यते तथा नीदुः नी धातुः दुः धातुः एवं ये धातवः तेषां प्रयोगे अपि यत् भेदवाक्यं दृश्यते तत् शब्दान्तरत्वात्। शब्दान्तरत्वात् नाम धातुना उच्यमानः इति न, भिन्नार्थत्वात् धातुना संस्पर्शः तस्य धातुना संस्पर्शः नास्ति, धातुना संस्पर्शः एव नास्ति नाम सम्बन्धः एव नास्ति। किं वदति गच्छन्तं प्रेरयति क्षरन्तीं क्षारयति इति तद्भेदं भिन्नं वाक्यं वर्तते, तत्र अर्थः अपि भिन्नः अस्ति। अतः तेन विवरणवाक्येन निजन्तधातोः वा नीधातोः दुहधातोः वा कश्चन सम्बन्धः एव नास्ति, संस्पर्शः एव नास्ति इति बोधयति। भेदवाक्यं तु यत् न्यन्ते, न्यन्ते नाम निजन्ते भेदवाक्यं यद् दर्श्यते तथा नीदुः विषयेऽपि यद् भेदवाक्यं दर्श्यते तद्भेदवाक्यं तेन धातुना सम्बद्धमेव न भवति। कुतः? तेन वाक्येन अर्थान्तरस्य कथनात् इति। गच्छन्तं प्रयुङ्क्ते इत्यादिना गमयति इत्यादौ न्यन्ते प्रकृतिप्रत्ययार्थयोः विभागप्रदर्शनाय यद्वाक्यं ग्रामं प्राप्नुवतीम् अजां प्रयुङ्क्ते क्षरन्तीं गां प्रयुङ्क्ते इत्यादि च नयति दोग्धि इत्यादौ प्रकृतिविषये प्रकृत्यर्थप्रदर्शकं वाक्यं तत्सर्वं गमयति इत्यादेः न्यन्तात् नयति दोग्धि इत्यादेश्च प्रयोगात् शब्दान्तरं भिन्नार्थमेव। किं वदति? गच्छन्तं प्रयुङ्क्ते नाम गमयति इत्यादिना गमयति इत्यादौ न्यन्ते प्रकृतिप्रत्ययार्थयोः विभागप्रदर्शनाय यद्वाक्यं प्रकृतिः वर्तते गम, तत्र अस्ति प्रत्ययः निच, नीचः अर्थः प्रयोगः प्रेरणं केवलधातोः गमनमर्थः इति प्रकृतिप्रत्यय अर्थः अत्र दर्शितः। प्रकृतिप्रत्ययार्थयोः विभागप्रदर्शनाय यद्वाक्यम् उक्तं तथा ग्रामं प्राप्नुवतीम् अजां प्रयुङ्क्ते अर्थात् ग्रामम् अजां नयति इति वाक्ये काचित् अजा ग्रामं प्राप्नुवती अस्ति, ताम् अजां कश्चन अन्यः गोपालकः च कश्चन पालकः अजापालकः प्रयुङ्क्ते। अतः तत्रापि विवरणवाक्यं वर्तते। इदं कस्य केवलधातोः विवरणवाक्यम्, अत्र प्रकृतिप्रत्ययविवरणवाक्यम् इति न चिन्तनीयम्। एवं क्षरन्तीं गां प्रयुङ्क्ते इत्यादि च अत्रापि केवलं दुहधातोः अर्थः वर्तते। नयति दोग्धि इत्यादौ प्रकृतिविषये प्रकृत्यर्थप्रदर्शकं वाक्यं तत्सर्वं गमयति इत्यादेः न्यन्तात् नयति दोग्धि इत्यादेश्च प्रयोगात् शब्दान्तरं भिन्नार्थमेव। तस्मात् न्यन्तात् अस्मात् केवलधातोः प्रयोगात् भिन्नवाक्यत्वेन प्रयोगात् भिन्नार्थमेव शब्दान्तरं
भिन्नार्थमेव तत् समानार्थकं न इति वदति। न हि एषः अर्थः धात्वर्थः परमार्थतः अदूरविप्रकर्षेण अर्थमात्रकथनमेतत्। एषः यः अत्र अर्थः विवरणवाक्ये प्रदर्शितः सः धातोः अर्थः नास्ति, परन्तु अदूरविप्रकर्षेण अदूरविप्रकर्ष नाम ईषत् सामीप्यात् केवलं विवरणम् अत्र दर्शितम्। अदूरविप्रकर्षेण अर्थमात्रकथनम् एतत्। यथा राजपुरुषादौ राज्ञः पुरुषः इत्यादि, तथा हि गच्छन्तं प्रयुङ्क्ते इत्यादौ वाक्ये प्रयोज्यकर्तुः निदर्शनं गमयति इत्यादौ ण्यन्ते प्रयोज्यक्रियामात्रं प्रतीयते। गच्छन्तं प्रयुङ्क्ते इत्यादौ वाक्ये प्रयोज्यकर्तृनिदर्शनं कर्तुः निदर्शनं गमयति इत्यादौ ण्यन्ते प्रयोज्यक्रियामात्रं प्रतीयते। अत्र विवरणवाक्ये प्रयोज्यकर्तुः निदर्शनं गमयति इत्यादौ ण्यन्ते, गमयति इति ण्यन्तप्रयोगे प्रयोज्यक्रियामात्रं, प्रयोज्यक्रिया नाम यं प्रेरयति शिष्यः प्रयोज्यः, तस्य क्रियामात्रमत्र प्रतीयते। प्रयोज्यस्तु स्वशब्द उपादानः देवदत्तम् इति। यत्र च एतद् भेदवाक्यं विदूरं ण्यन्ते नयति इत्यादीनां सुतरां न ह्यत्र स एव अर्थः इतोपि विस्तृतेन उपस्थाप्यते। एवं च एतावता किं सिद्धम् इति चेत् दुः नी दुः इति एवं ये धातवः सन्ति तत्र व्यापारद्वयमर्थः इति पूर्वमुक्तः। अनन्तरं अतः सर्वत्रापि कर्तुरीप्सिततमं कर्म इत्यनेनैव गोः अपि कर्मसंज्ञा सिद्ध्यति, पयसः अपि कर्मसंज्ञा सिद्ध्यति, उभयोः अपि प्रधानत्वं भवति इति पूर्वं यत् प्रतिपादितं तत् सर्वम् अपास्तम्। अतः सिद्धान्तः कः इति चेत् अनन्तरं कारिकया बोधयति। अस्यामपि कारिकायां किं पठितं, नीदुः विषये अपि निजन्ते यथा विवरणवाक्यं पश्यामः तथैव विवरणवाक्यं पश्यामः। अतः निजन्तवद् अत्रापि प्रक्रिया भवति, कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इत्यनेनैव भवति इति वक्तुं शक्यते इति न चिन्त्यम्। कुतः इति चेत् विवरणवाक्यं भिन्नं, धातुः भिन्नः, उभयोः अपि समानत्वं नास्ति इति प्रतिपादितम्। एवं च प्रधानकर्म उभयमपि प्रधानकर्म इति वक्तुं न शक्यते इति सिद्धान्तं पुनः अत्र बोधयति। यथैव एकमपादानं शास्त्रे भेदेन दर्शितं तथैकमेव कर्मापि भेदेन प्रतिपादितम्। एषः विषयः ईषत् अस्माभिः आरम्भे पठितः, स्मरन्ति वा? कारकस्य लक्षणनिरूपणे बौद्धार्थस्यापि कारकत्वं, यथा धननाशं करोति, अभावादिषु यत्र शक्तिः एव न दृश्यते तत्रापि, अथवा शक्त्या करोति इत्यादिषु शक्तिः पृथक् न भासते तथापि तत्र कारकत्वमाश्रित्य विभक्तयः दृश्यन्ते इति कश्चन विचारः पठितः। तस्मिन् प्रसङ्गे बौद्धार्थमादाय कारकत्वं वक्तुं शक्यते इति सिद्धान्तः कश्चन पठितः। तत्र भाष्यप्रमाणमपि बहुधा प्रदर्शितं कारिकासु। तस्मिन् प्रसङ्गे बौद्धार्थनिर्णयवेलायाम् अपादानस्य कश्चन विचारः अधीतः। कः सः विचारः इति चेत् माथुराः पाटलीपुत्रेभ्यः आद्यतराः इत्यादयः प्रसङ्गाः। तत्रैव स्मरन्ति वा? विस्मृतं वा सर्वम्? विस्मृतं प्रायः, केऽपि न भाषन्ते।
भवतु पुनरेकवारं तद् द्रष्टव्यं बहोः कालात् प्रागधीतं खलु जुलै मासे वा प्रायः अधीतम् अतः विस्मरणं भवति कदाचित् भवतु तत्र प्रसङ्गः अत्र किमर्थं स्मारितः सः इति चेत् बौद्धार्थमादाय एव अपादानस्यापि एकैनेव सूत्रेण व्यवहारः शक्यः इति कश्चन सिद्धान्तः अस्ति ध्रुवमुपाये अपादानम् इत्यारभ्य बहूनि सूत्राणि अपादानसंज्ञाविधायकानि सूत्राणि अष्टाध्याय्यां नाम 8 सूत्राणि प्रायः प्रतिपादितानि तत्र सर्वत्रापि भीत्रार्थानां भयहेतुः पराजयरसोढः आख्यातोपयोगे अन्तर्धोयेनादर्शनमिच्छति इति सूत्राणि वर्तन्ते तत्र वस्तुतः एतानि सूत्राण्येव नापेक्षन्ते एतैः सूत्रैः अपादानसंज्ञा या उच्यते सा संज्ञा भीत्रार्थानां भयहेतुः इत्यनेनैव सिद्ध्यति इति भाष्ये कश्चन सिद्धान्तः प्रतिपादितः किमर्थम् इमानि सूत्राणि प्रणीतानि इति चेत् अध्येतृबुद्धि अवगमनाय यः अधीते सः सारल्येन अवगच्छेत् तान् सर्वान् विषयान् इति धिया पृथक् पृथक् सूत्राणि प्रणीतानि तत्र हेतुं दर्शयति एवं कर्मविषयेऽपि तथैव सर्वमपि कर्म समानं परन्तु भिन्नैः सूत्रैः किमर्थं कर्मसंज्ञा उक्ता इति चेत् केवलं सारल्येन स्पष्टतायै अवगमनाय च इति अस्यां कारिकायां बोधयति इतः आरभ्य पुनः वयं तदा अनन्तरं पठिष्यामः